श्री रामचंद्र द्वारा रचित शंभु स्तुति। नमामि शंभुं पुरुषं पुराणं, नमामि सर्वज्ञं पारभावम्, नमामि रुद्रं प्रभुमक्षयन्तं, नमामि सर्वं शिरसा नमामि, नमामि देवं परमाव्ययन्तं, उमापतिं लोकगुरुं नमामि, नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि, नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपं, नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि, नमामि गौरीप्रियमव्ययन्तं, नमामि नित्यं शरमाक्षरं तं, नमामि चिद्रूपममेयभावं, त्रिलोचनं तं शिरसा नमामि, नमामि कारुण्यकरं भवस्या, भयङ्करं वापि सदा नमामि, नमामि दातारमभीप्सितानां, नमामि सोमेशमुमेशमादौ, नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं, नमामि पुण्यं सदसद्व्यातिं, नमामि तं पापहरं नमामि, नमामि विश्वस्य हिते रतं तं, नमामि रूपापि बहूनि धत्ते, यो विश्वगोप्ता सदसप्रणेता, नमामि तं विश्वपतिं नमामि, यज्ञेश्वरं सम्प्रतिहव्यकव्यं, तथा गतिं लोकसदाशिवो य, आराधितो यश्च ददाति सर्वं, नमामि दानप्रियमिष्टदेवं, नमामि सोमेश्वरस्वतन्त्रम्, उमापतिं तं विजयं नमामि, नमामि विघ्नेश्वरनन्दिनाथं, पुत्रप्रियं तं शिरसा नमामि, नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि, नमामि गङ्गाधरमीशमेयम्, उमाधवं देववरं नमामि, नमाम्यजादेशपुरन्दरादि सुरासुरैर्चेत्पादपद्यं, नमामि देवी मुखवादनानाम्, इक्षार्थमक्षितृतीयं यच्छत्, पञ्चामृतैर्गन्धसुधूपदीपे, विचित्रपुष्पैर्विविधैश्च मन्त्रे, अन्नप्रकारे सकलोपचारे, सम्पूजितं सोममहं नमामि। इति श्री ब्रह्म महापुराणे शंभु स्तुतिः संपूर्णम्। श्री रामचंद्र द्वारा रचित शंभु स्तुति। नमामि शंभुं पुरुषं पुराणं,
नमामि सर्वज्ञं पारभावम् नमामि रुद्रं प्रभुमक्षयन्तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययन्तम् उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्या भयङ्करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यातिं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसप्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो य आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवं नमामि सोमेश्वरस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमीयम् उमाधवं देववरं नमामि नमाम्यजादेशपुरन्दरादि सुरासुरैर्चेत्पादपद्यं नमामि देवी मुखवादनानाम् इक्षार्थमक्षित्रितयं यच्छत् पञ्चामृतैर्गन्धसुधूपधीपे विचित्रपुष्पैर्विविधैश्च मन्त्रे अन्नप्रकारे सकलोपचारे सम्पूजितं सोममहं नमामि इति श्री ब्रह्ममहापुराणे शंभुस्तुतिः संपूर्णम्। श्री रामचंद्र द्वारा रचित शंभु स्तुति। नमामि शंभुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावम् नमामि रुद्रं प्रभुमक्षयन्तं
नमामि सर्वं शिरसा नमामि। नमामि देवं परमाव्ययन्तम् उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं। नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमाक्षरं तं। नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्या भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्व्यातिं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसप्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो य आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवं। नमामि सोमेश्वरस्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीयम् उमाधवं देववरं नमामि। नमाम्यजादेशपुरन्दरादि सुरासुरैर्चेत्पादपद्यम्। नमामि देवी मुखवादनानाम् इक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृतैर्गन्धसुधूपधीपे विचित्रपुष्पैर्विविधैश्च मन्त्रे अन्नप्रकारे सकलोपचारे सम्पूजितं सोममहं नमामि। इति श्री ब्रह्ममहापुराणे शंभुस्तुतिः संपूर्णम्। श्री रामचंद्र द्वारा रचित शंभु स्तुति। नमामि शंभुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावम्। नमामि रुद्रं प्रभुमक्षयन्तं नमामि सर्वं शिरसा नमामि। नमामि देवं परमाव्ययन्तम्
उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं, नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं, नमामि विश्वोद्भवबीजरूपं। नमामि विश्वस्थितिकारणं तं, नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययन्तं, नमामि नित्यं शरमक्षरं तं। नमामि चिद्रूपममेयभावं, त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य, भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां, नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं, नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्व्यातिं, नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं, नमामि रूपापि बहूनि धत्ते। यो विश्वगोप्ता सदसप्रणेता, नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहव्यकव्यं, तथा गतिं लोकसदाशिवो य। आराधितो यश्च ददाति सर्वं, नमामि दानप्रियमीष्टदेवं। नमामि सोमेश्वरस्वतन्त्रम्, उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं, पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमेयम्, उमाधवं देववरं नमामि। नमाम्यजादेशपुरन्दरादि सुरासुरैर्चेत्पादपद्यम्। नमामि देवी मुखवादनानाम्, इक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृतैर्गन्धसुधूपदीपे, विचित्रपुष्पैर्विविधैश्च मन्त्रैः। अन्नप्रकारे सकलोपचारे, सम्पूजितं सोममहं नमामि। इति श्री ब्रह्ममहापुराणे शंभुस्तुतिः संपूर्णम्। श्री रामचंद्र द्वारा रचित शंभु स्तुति। नमामि शंभुं पुरुषं पुराणं, नमामि सर्वज्ञमपारभावम्। नमामि रुद्रं प्रभुमक्षयन्तं, नमामि सर्वं शिरसा नमामि। नमामि देवं परमाव्ययन्तं, उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं,
नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोद्भवबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्या भयङ्करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यातिं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसप्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो य आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवं नमामि सोमेश्वरस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमेयम् उमाधवं देववरं नमामि नमाम्यजादेशपुरन्दरादि सुरासुरैर्चेत्पादपद्यं नमामि देवी मुखवादनानाम् इक्षार्थमक्षित्रितयं यच्छत् पञ्चामृतैर्गन्धसुधूपधीपे विचित्रपुष्पैर्विविधैश्च मन्त्रे अन्नप्रकारे सकलोपचारे सम्पूजितं सोममहं नमामि इति श्री ब्रह्ममहापुराणे शंभुस्तुतिः संपूर्णम्। श्री रामचंद्र द्वारा रचित शंभु स्तुति। नमामि शंभुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयन्तं नमामि सर्वं शिरसा नमामि नमामि देवं परमाव्ययन्तं उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं
नमामि विश्वोद्भवबीजरूपम् नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययन्तं नमामि नित्यं शरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्या भयङ्करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यातिं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहूनि धत्ते यो विश्वगोप्ता सदसप्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहव्यकव्यं तथा गतिं लोकसदाशिवो य आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवं नमामि सोमेश्वरस्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि नमामि गङ्गाधरमीशमेयम् उमाधवं देववरं नमामि नमाम्यजादेशपुरन्दरादि सुरासुरैर्चेत्पादपद्यं नमामि देवी मुखवादनानाम् इक्षार्थमक्षित्रितयं यच्छत् पञ्चामृतैर्गन्धसुधूपधीपे विचित्रपुष्पैर्विविधैश्च मन्त्रे अन्नप्रकारे सकलोपचारे सम्पूजितं सोममहं नमामि इति श्री ब्रह्ममहापुराणे शम्भुस्तुतिः सम्पूर्णम्।